नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। राज्यपालस्य औद्योगिकवसतेः राजभवन इति नाम लोकभवन इति नूतननाम्ना परिवर्तनं कृत्वा केरळराज्यपालः श्री राजेन्द्र अर्लाकर् आराष्ट्रं राजभवन इति राज्यपालस्य गृहनाम लोकभवन इति नूतननाम्ना पुनഃस्थापितुं केन्द्रसर्वकार मन्त्रालयः अतीतमासे एव विज्ञापनं कृतवान् आसीत्। असम राज्यपालः लक्ष्मण प्रसाद आचार्य, बंगाल राज्यपालः श्री CV आनन्दबोस् महोदयः एतदर्थं विज्ञापनं कृतवन्तौ आस्ताम्। राजभवनानि जनैः सह सहवर्तित्वेन वर्तनीयम्, अतः एव लोकभवन इति नाम्ना परिवर्तनीयं भवेत् इति सुप्रधान निर्णयः कर्तुं राज्यपालानां समारोहे केरळराज्यपालः श्री राजेन्द्र अर्लेकर् पूर्वं निर्दिष्टः अस्ति। असम राज्ये दलितविभागेषु वर्तमानं 6 जनविभागेषु अपि दलितवर्णपदवीं दातुं राज्यसर्वकारस्य निर्णयस्य पश्चात् आदिवासी गोत्रछात्र संघः निर्णयं विरुध्य बृहत् प्रतिषेधः आराज्यं व्याप्नुवन्ति। बोडोलैंड विश्वविद्यालये सदस्यः आदिवासी छात्राः बोडोलैंड सभामण्डले आगत्य आक्रमणं कृतवन्तः सन्ति। जिल्ला मण्डलाध्यक्ष नेतृत्वे सञ्जातचर्चायाः परमेव संघर्षस्य परिवर्तनम् अजायत। मन्त्रिमण्डलस्य निर्णयः वर्तमान आदिवासी जनेभ्यः समस्तमेखलासु अप्रातिनिध्यानि भवेयुः इत्यारोप्य एव संघर्षः अजायत। राज्यमुख्यमन्त्री श्री हिदण्डबिश्व महोदयः कार्याणि सुगमरीत्या अवगम्य पठित्वा च पुनर्निर्णयं करिष्यतीति प्रक्षोभकनेतॄन् न्यवेदयत्। धन्यवादः।